ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र कर्तुः क्यङ्सलोपश्च इत्यत्र उपमानात् कर्तुः सुबन्तात् आचारे क्यङ् वा स्यात् इत्येतस्मिन् अर्थे यः क्यङ् अस्माभिः विधीयमानः अस्ति तदन्तर्गतत्वेन हरिताय इति यः क्यन्तः धातुः विगतपाठे साधितः आसीत् तस्य अवशिष्टानि रूपाणि उक्तानि। ततः गुर्वी इव आचरति गुरूयते, तत्र प्रमोदभावः भवति क्यङ्मानिनोश्च। सपत्नी इव आचरति सपत्नायते इति शत्रुवाचकात्। स्वामिवाचकात् तु सपतीयते, भर्तृवाचकात् तु सपत्नीयते इत्येव भवति। तत्र प्रमोदभावः न भवति, स्वामिवाचकात् तु भवति। ततः युवतिरिवाचरति युवायते, पट्वी मृद्व्यौ इव आचरति पट्वी मृदूयते। इमानि रूपाणि भवन्ति। ततः नकोपधायाः इति पुमदभावनिषेधः स्मारितः क्यङ्मानिनोश्चेति पाचिकायते इत्यत्र क्यङि परतः न प्रवर्तते, अन्यथा पाचकायते इति स्त्रियामपि स्यात्। नाम कस्याश्चित् पाचिकायाः यदि प्रसङ्गः स्यात्, पाचिका इव आचरति इत्यत्रापि पाचकायते इति स्यात्, परन्तु तथा न भवति। पाचके इव आचरति पाचकायते इति तु सम्भवति। पाचिकेवाचरति पाचिकायते इत्येव अपेक्षितम्। अतः नकोपधायाः इति पठितः पुंवदभावनिषेधः स्मारितः। ततः आचारे अवगल्भ क्लीबहोडेभ्यः क्विवा वक्तव्यः इति वार्तिकम् अस्माभिः आरब्धम्। तत्रोक्तं वाग्रहणात् क्यङपि भवति। अवगल्भादयः इति पचाद्यजन्ताः भवन्ति। किञ्च क्विपसन्नियोगेन अनुदात्तत्वम् अनुनासिकत्वं च अच प्रत्ययस्य प्रतिज्ञायते इत्युक्तम्। तेन तं नाम अत्र तं भवति इति भावः। ततः अवगल्भते क्लीबते इति ओडते इत्यादीनि रूपाणि साधितानि। ततः उक्तं भूतपूर्वादपि अनेकाचः आम्, नाम भूतपूर्वात् अपि अनेकाचः आम्, नाम भूतपूर्वां गतिमाश्रित्य अत्र आम् भवति। ततश्च प्रकृते एवं भूतपूर्वगतिम् आश्रित्य लिटि आमः अनुप्रयोगः आम् प्रत्ययः भविष्यति। ततः कृभस्तीनाम् अनुप्रयोगः भविष्यति इति अस्मिन् एतादृशव्याख्याने किं ज्ञापकं भवति इति चेत् तत्र उक्तम् एतद् वार्तिकारम्भसामर्थ्यात् इति। अन्यथा क्विप् तु सर्वप्रातिपदिकेभ्यः क्विब् वा वक्तव्यः इति पठिष्यमाणेन वार्तिकेनैव खलु सिद्ध्यति इत्युक्तं। ततश्च न च अवगल्भते इत्यादि सिद्धिस्तत्फलम्, नाम वार्तिकस्य आरम्भः अवगल्भते इत्यादि सिद्धिः तस्य फलं नास्ति, तस्य प्रयोजनं नास्ति। कुतः? केवलानाम् एव आचारेपि वृत्तिसम्भवात्, नाम केवलाः अवपुसर्गपूर्वकः गल्भ इति अथवा क्वीब् इति होड्र् इति धातुः च तस्य आचारार्थे अपि वृत्तिः भवितुमर्हति। कुतः? धातूनाम् अनेकार्थत्वात्। ततः लिटः एकमेकं रूपम् अग्रे उक्तम् अस्ति। तत्तु रूपं, तानि तु रूपाणि अस्माभिः साधनीयानि सन्ति। लिट आरभ्य रूपाणि वक्तव्यानि सन्ति। विशेषेण अत्र पूर्वोत्तरपक्षोपस्थापनपूर्वकं या काचित् चर्चा अस्माभिः क्रियमाणा अस्ति, तत्र इतोपि कश्चन विचारः अवशिष्टः अस्ति, यः व्याख्यायां प्रतिपादनीयः अस्ति। अतः गतपाठस्य अन्ते प्रवृत्तं विचारं सकृत् पठित्वा, नाम व्याख्यायां यः विचारः प्रवृत्तः
तं पठित्वा पुनः अग्रे वयं यास्यामः। व्याख्याता कथयति, व्याख्याता उक्तवान्, एतद्वार्तिकेनेति नाम ततः पूर्वं तेन पृष्टं खलु भूतपूर्वगत्याश्रयेण प्रमाणमाह इति, नाम प्रमाणं किमिति विवक्षितं खलु, अतः प्रमाणं स्वीकरोतु इति। एतद्वार्तिकेति सर्वप्रातिपदिकेभ्यः क्विवा वक्तव्यः इति वक्ष्यमाणवार्तिकादेव अवगल्भते अवजगल्भे इत्यादिसिद्धौ पुनः एभ्यः क्विविधानं तत्सन्नियोगेन अन्त्यवर्णस्य अनुदात्तत्वा अनुनासिकत्वप्रतिज्ञापनार्थं सत् भूतपूर्वगत्या अनेकाच्त्वाश्रयणं ज्ञापयति इत्यर्थः। ननु अनुदात्तत्वानुनासिकत्वप्रतिज्ञानस्य आत्मनेपदसिद्धौ उपक्षीणत्वात् कथम् उक्तज्ञापकता इत्याशङ्क्य निराकरोति, न च अपगल्भते इत्यादिसिद्धिस्तत्फलमिति कुतित्यताः केवलानामिति। अचप्रत्ययरहितानां धातुपाठसिद्धानाम् अनुदात्तेताम् एव गल्भः धातूनाम् अवगल्भ इवाचरति इत्याद्यर्थेषु वृत्तिसम्भवात्। तच्च कुत इत्यतः धातूनाम् अनेकार्थत्वात्। एवञ्च आचारे वगल्भक्लीबहो इति क्विबुविधानम् अनुबन्धासञ्जनार्थं, अनुबन्धस्य आसञ्जनार्थं सत् भूतपूर्वगत्या अनेकाच्त्वाश्रयणं ज्ञापयति इति सिद्धम् इति। अनुबन्धोऽपि तत्र भवतु, अनुबन्धस्य आसञ्जनार्थं, नाम अनुबन्धस्य तत्र प्रापणार्थम्, अनुबन्धत्वस्य नाम अचः अनुबन्धत्वं तत्र भवतु इति विधानार्थं सत् भूतपूर्वगत्या अनेकाच्त्वाश्रयणं ज्ञापयति, भूतपूर्वगत्या अनेकाच्त्वाश्रयणमपि ज्ञापयति इति सिद्धं, नाम इति सिद्धं भवति इति वार्तिकारम्भसामर्थ्यादेव इदमत्र मन्यते अथवा मन्यमानम् अस्ति इति भावः। एतावत्पर्यन्तः व्याख्यागतः भागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे नामधातुप्रकरणस्य सप्तमः पाठः प्रवृत्तोऽभूत्। अधुना तावत् अस्मत्क्रमे तिङन्ते नामधातुप्रकरणस्य अस्य अष्टमः पाठः तत्र आरब्धो भवति। तत्र इदानीम् इतोपि कञ्चन पूर्वपक्षम् उपस्थाप्य ग्रन्थकारः बालमनोरमाग्रन्थकारः अग्रे कथयन् अस्ति। अतः सः कं विचारम् उपस्थापयन् अस्ति तदीयं विचारं श्रुत्वा पुनः ग्रन्थे यः मूल्यविचारः उच्यमानः अस्ति तमपि विचारमादाय वयम् अग्रे नाम तमपि अग्रिमविचारानपि वयं पठिष्यामः। आम्, कथयति, न च सर्वप्रातिपदिकेभ्यः क्विवा वक्तव्यः इति क्विपि अवगल्भति इत्यादि वारणाय अनुबन्ध आसञ्जनम् उपक्षीणम् इति कथं तस्य उक्तज्ञापकते इति वाच्यं। पुनरपि न तृप्तः अस्ति पूर्वपक्षी नाम सः प्रदत्तेन समाधानेन तथा समाहितः नासीत्, पुनः आक्षिपति। कथयति, सर्वप्रातिपदिकेभ्यः इति वार्तिकेन क्विपि तथा प्रयोगे इष्टापत्तेः भूतपूर्व आश्रयणपरभाष्यप्रामाण्येन सर्वप्रातिपदिकेभ्यः क्विपिति वार्तिकस्य अवगल्भादिभ्यः अप्रवृत्तिविज्ञानाद्वा इत्यास्तां तावत्। नाम भोः, भाष्यम् अपि अत्र प्रमाणं भवति। भाष्ये अत्र भूतपूर्वाश्रय चर्चा कृता वर्तते, अतः अस्माभिः एवमेव अत्र व्याख्यातव्यं वर्तते इति भावः। अग्रे कथयति, आचारे अवगल्भ इत्यत्र अव इत्येतस्य प्रयोजनमाह। अव इति उपसर्गेति मूले पश्यन्तु। अव तत्र वार्तिके मूले किं कथयति, वार्तिके अव इति उपसर्गविशिष्टपाठात् केवलात् उपसर्गान्तरविशिष्टाच्च क्यङेवेति माधवादयः। केवलात् किं कथयति पश्यन्तु, उपसर्गविहीनात्
गल्भादिशब्दात् इत्यर्थः। यदि गल्भशब्दः उपसर्गेण एव सिद्ध्येत इति नास्ति खलु, सः तु उपसर्गं विना अपि सिद्ध्यति। पुनः मूले पठामः। वार्तिके अव इति उपसर्गविशिष्टात् नाम उपसर्गसहितात् पाठात् केवलात् उपसर्गान्तरविशिष्टाच्च विषयद्वयमस्ति। केवलात् उपसर्गान्तरविशिष्टात् च। केवलात् इत्यस्य अर्थः तु कृतः उपसर्गविहीनात् गल्भादिशब्दात् इत्यर्थः। अग्रे कथयति उपसर्गान्तरे इति प्रगल्भानुगल्भादिशब्दादित्यर्थः। नाम प्र उपसर्गः वा अनुपसर्गः वा क्यङेवेति नाम क्यङ् एव न तु क्विप् इत्यर्थः इति माधवादयः इति अस्वरसोदभावनं कथयति। नाम माधवादयः एवं प्रतिपादयन्ति इति। नाम तत्र क्विप् नाम यदि अव इति उपसर्गः नाम शुद्धः धातुः अस्ति, शुद्धाः एते गल्भादयः वर्तन्ते, अथवा अन्यः उपसर्गः प्र अनु इत्येवं रीत्या वर्तते, तर्हि तत्र क्यङेव तत्र क्विप् न इति माधवादयः केचन कथयन्ति। परन्तु तत्र माधवादीनां नामसङ्कीर्तनं विशेषेण अत्र यत् कृतं वर्तते तत्र स्वारस्य नाम अस्य स्वकीया तत्र रुचिः नास्ति ग्रन्थकारस्य, अस्वारस्यं वर्तते। तदेव कथयति इति अस्वरसोद्भावनं। कुतः अस्वरसोद्भावनम् अत्र क्रियते नाम किमर्थं माधवादीनाम् इदं मतमत्र नावगम्यते, तत्र न आद्रीयते इति चेत् कथयति तद्बीजमाह तङ्नेति तु उचितं, तङ् न इति तु उचितं। कुतः कथयति केवलाद् उपसर्गान्तरविशिष्टाच्च गल्भशब्दात् सर्वप्रातिपदिकात् गल्भशब्दात् प्रगल्भादिशब्दाच्च अनेन क्विवभावेपि सर्वप्रातिपदिकेभ्यः इति क्विब् इति वार्तिकेन क्विब् निर्वाधः। एवं खलु। यतः क्विप् तु तथापि प्राप्स्यते एव खलु, सर्वप्रातिपदिकेभ्यः क्विब् वा वक्तव्यः इति। परन्तु क्विब् निर्बाधः नाम क्विब् भवितुम् अर्हत्येव, क्लेशः एव नास्ति। अतः प्रकृते अवग्रहणं क्विपः निवृत्त्यर्थं क्यङ एव च विधानार्थम् इति नास्ति भोः कथयति। परन्तु अवपूर्वत्व एव अनुबन्ध आसञ्जनात् आत्मनेपदमेव तत्र न इति वक्तुम् उचितमित्यर्थः। नाम अवपूर्वत्व एव अनुबन्धः नाम अव उपसर्गपूर्वस्य अनुबन्धस्य आसञ्जनं नाम तत्र निवेशः अथवा अव इति वार्तिके पठितः वर्तते, अथवा अव उपसर्गपूर्वकः गल्भधातुः पठितः वर्तते इति भावः। आसञ्जनशब्दं दृष्ट्वा भीतिः मास्तु। नाम तत्र आङ् उपसर्गपूर्वकः सञ्जधातुः प्रकृते ल्युडन्तः तदेव नाम तस्य पाठः वा अथवा तस्य तत्र अव उपसर्गपूर्वकस्य गल्भधातुना सह अव इत्येतस्य सन्निधिः वा इति एतादृशः अर्थः ग्राह्यः। अतः आत्मनेपदमेव तत्र न इति वक्तुम् उचितमित्यर्थः। नाम तङ् नेति तु उचितं, नाम तङ् न भवति। एतादृशः सिद्धान्तः यदि उच्यते तर्हि किञ्चित् वैलक्षण्यं भवति। एवं खलु, विरोधोऽपि न भवति। अग्रे यद् वार्तिकं पठिष्यते तेन प्राप्तस्य क्विपः पुनः निवृत्तिः न वक्तव्या स्यात्, यतः तेन तु क्विप् प्राप्यमाण एव अस्ति। अतः अव उपसर्गः यदि नास्ति, शुद्धः यदि धातुः उपसर्गान्तरञ्च यदि अस्ति तर्हि तत्र तङ्न परस्मैपदत्वं भवति, परस्मैपदित्वं भवति अथवा परस्मैपदप्रत्ययविधानं भवति। एतादृशं प्रयोजनं किञ्चित् उच्यते यदि तर्हि तत्तु उचितम् इति माधवादीन् खण्डयन् अस्ति दीक्षितः। समीचीनम्। एवं तर्हि किमायातम् एतावता इदमायातं यत् आमः अनुप्रयोगः अत्र भवत्येव इति।
भूतपूर्वगतिम् आश्रित्य। एतद्वार्तिकारम्भसामर्थ्यात् भूतपूर्वगतिः अत्र आश्रीयते। भूतपूर्वगतिश्च सर्वत्र अचप्रत्ययान्ता एव तत्र अनेकाचत्वञ्च वर्तते। अतः कास्यनेकाचाः आं वक्तव्यलिटि इति अत्र प्रवर्तते एव इति भावः। एवं खलु। अतः रूपाणि वदामः अधुना। तत्र लिटि तत्र अवगल्भाञ्चक्रे, अवगल्भाञ्चक्राते, अवगल्भाञ्चक्रिरे, अवगल्भाञ्चक्रिषे, अवगल्भाञ्चक्राथे, अवगल्भाञ्चक्रिड्वे, अवगल्भाञ्चक्रे, अवगल्भाञ्चक्रिवहे, अवगल्भाञ्चक्रिमहे। भूलिटि अवगल्भां बभूव, अवगल्भां बभूवतुः, अवगल्भां बभूवुः, अवगल्भां बभूविथ, अवगल्भां बभूवथुः, अवगल्भां बभूव, अवगल्भां बभूव, अवगल्भां बभूविव, अवगल्भां बभूविम। असिलिटि अवगल्भामास, अवगल्भामासतुः, अवगल्भामासुः, अवगल्भामासिथ, अवगल्भामासथुः, अवगल्भामास, अवगल्भामास, अवगल्भामासिव, अवगल्भामासिम। एवं खलु। ततः तत्र लुटि रूपाणि वदामः। लिटि रूपाणि उक्तानि खलु, इदानीं लुटि। तत्र अवगल्भिता, अवगल्भितारौ, अवगल्भितारः, अवगल्भितासि, अवगल्भितास्थः, नैव अवगल्भितासे, अवगल्भितासाथे, अवगल्भिताद्वे, अवगल्भिताहे, अवगल्भितास्वहे, अवगल्भितास्महे। लृटि अवगल्भिष्यते, अवगल्भिष्येते, अवगल्भिष्यन्ते, अवगल्भिष्यसे, अवगल्भिष्येथे, अवगल्भिष्यध्वे, अवगल्भिष्ये, अवगल्भिष्यावहे, अवगल्भिष्यामहे। लोटि अवगल्भताम्, अवगल्भेताम्, अवगल्भन्ताम्, अवगल्भस्व, अवगल्भेताम्, अवगल्भध्वम्, अवगल्भे, अवगल्भा, नैव अवगल्भै, अवगल्भावहै, अवगल्भामहै। लङि नैव तत्र अडागमः भविष्यति खलु। अवागल्भता, अवागल्भेताम्, अवागल्भन्ताम्, अवागल्भथाः, अवागल्भेथाम्, अवागल्भध्वम्, अवागल्भे, अवागल्भावहि, अवागल्भामहि। विध्रिङि अवगल्भेता, अवगल्भेयाताम्, अवगल्भेरन्, अवगल्भेथाः, अवगल्भेयाथाम्, अवगल्भेध्वम्, अवगल्भेया, अवगल्भेवहि, अवगल्भेमहि। आशीर्लिङि अवगल्भिषीष्ट, अवगल्भिषीयास्ताम्, अवगल्भिषीरन्, अवगल्भिषीष्ठाः, अवगल्भिषीयास्थाम्, अवगल्भिषीध्वम्, अवगल्भिषीय, अवगल्भिषीवहि, अवगल्भिषीमहि। ततः लुङि अवागल्भिष्टा, अवागल्भिषाताम्, अवागल्भिषत, अवागल्भिष्ठाः, अवागल्भिषाथाम्, अवागल्भिध्वम्, अवागल्भिषि, अवागल्भिष्वहि, अवागल्भिष्महि। लृङि अवागल्भिष्यत, अवागल्भिष्येताम्, अवागल्भिष्यन्त, अवागल्भिष्यथाः, अवागल्भिष्येथाम्, अवागल्भिष्यध्वम्, अवागल्भिष्ये, अवागल्भिष्यावहि, अवागल्भिष्यामहि। इमानि रूपाणि भवन्ति। इदानीं तत्र क्विब् विकल्पेन खलु। अतः पक्षे क्यङ् भवति इति उक्तं खलु। क्यङः पक्षे अपि रूपाणि वदन्तः गच्छामः। यद्यपि लटि एतावता अस्माभिः क्विपि रूपाणि उक्तानि सन्ति, परन्तु तत्र क्रमशः समापयन्तः गच्छामः। यङः क्षन्तव्यः, क्यङः पक्षे अपि वदन्तः गच्छामः। तत्र क्यङि अवगल्भ्य इति खलु धातुः सम्भवति क्यङन्तः। यतोहि अवगल्भ इति तु क्विबन्तः, परन्तु क्यङन्तश्चेत् अवगल्भ्य, अवगल्भ्य इति न स्यात् खलु। अवगल्भ क्यङ्, क्यङि परतः अकृत्सार्धातुकयोर्दीर्घत्वेन दीर्घयति। अवगल्भाया इति नामधातुः क्यङः पक्षे भवेत्। अतः लटि अवगल्भायते, अवगल्भायेते, अवगल्भायन्ते,
अवगल्भायसे अवगल्भायेथे अवगल्भायध्वे अवगल्भाये अवगल्भायावहे अवगल्भायामहे एवं रूपाणि अवगन्तव्यानि। ततः लिटि क्रीं लिटि अवगल्भायां चक्रे अवगल्भायां चक्राते अवगल्भायां चक्रिरे अवगल्भायां चक्रिषे अवगल्भायां चक्राथे अवगल्भायां चक्रुड्वे अवगल्भायां चक्रे अवगल्भायां चक्रिपहे अवगल्भायां चक्रिमहे। ततः भुवि लिटि अवगल्भायां बभूव अवगल्भायां बभूवतुः अवगल्भायां बभूवुः अवगल्भायां बभूविथ अवगल्भायां बभूवथुः अवगल्भायां बभूव अवगल्भायां बभूव अवगल्भायां बभूविव अवगल्भायां बभूविम। असि लिटि अवगल्भायामास अवगल्भायामासतुः अवगल्भायामासुः अवगल्भायामासिथ अवगल्भायामासथुः अवगल्भायामास अवगल्भायामास अवगल्भायामासिव अवगल्भायामासिम। लुटि अवगल्भायिता अवगल्भायितारौ अवगल्भायितारः अवगल्भायितासे अवगल्भायितासाथे अवगल्भायिताद्वे अवगल्भायिताहे अवगल्भायितास्वहे अवगल्भायितास्महे। लृटि अवगल्भायिष्यते अवगल्भायिष्येते अवगल्भायिष्यन्ते अवगल्भायिष्यसे अवगल्भायिष्येथे अवगल्भायिष्यद्वे अवगल्भायिष्ये अवगल्भायिष्यावहे अवगल्भायिष्यामहे। लोटि अवगल्भायताम् अवगल्भायेताम् अवगल्भायन्ताम् अवगल्भायस्व अवगल्भायेथाम् अवगल्भायध्वम् अवगल्भायै अवगल्भायावहै अवगल्भायामहै। लङि अवागल्भायत अवागल्भायेताम् अवागल्भायन्त अवागल्भायथाः अवागल्भायेथाम् अवागल्भायध्वम् अवागल्भाये अवागल्भायावहि अवागल्भायामहि। ततः विधिलिङि अवगल्भायेत अवगल्भायेयाताम् अवगल्भायेरन् अवगल्भायेथाः अवगल्भायेयाथाम् अवगल्भायेध्वम् अवगल्भायेया अवगल्भायेवहि अवगल्भायेमहि। ततः आशीर्लिङि अवगल्भायीषीष्ट अवगल्भायीषीयास्ताम् अवगल्भायीषीरन् अवगल्भायीषीष्ठाः अवगल्भायीषीयास्थाम् अवगल्भायीषीढ्वम् अवगल्भायीषीय अवगल्भायीषीवहि अवगल्भायीषीमहि। लुङि अवगल्भायिष्ट अवगल्भायिषाताम् अवगल्भायिषत अवगल्भायिष्ठाः अवगल्भायिषाथाम् अवगल्भायिढ्वम्। क्षन्तव्यः अत्र अडागमः अपि भवति खलु, पुनः वदामि। अवागल्भायिष्ट अवागल्भायिषाताम् अवागल्भायिषत अवागल्भायिष्ठाः अवागल्भायिषाथाम् अवागल्भायिढ्वम् अवागल्भायिषि अवागल्भायिष्वहि अवागल्भायिष्महि। ततः लृङि अवागल्भायिष्यत अवागल्भायिष्येताम् अवागल्भायिष्यन्त अवागल्भायिष्यथाः अवागल्भायिष्येथाम् अवागल्भायिष्यध्वम् अवागल्भायिष्ये अवागल्भायिष्यावहि अवागल्भायिष्यामहि। समीचीनम्। इदानीं क्लीबधातोः तत्र लटि तु अस्माभिः रूपाणि उक्तानि एव, परन्तु तत्र लिटि तत्रापि क्विपः पक्षे, नाम लिडादिषु तत्रापि क्विपः पक्षे आदौ वदामः, ततः क्यङः पक्षे पश्चात् वदिष्यामः। तत्र क्लीबाञ्चक्रे इति मूले रूपं दत्तमस्ति खलु, वदामः। क्लीबाञ्चक्रे क्लीबाञ्चक्राते क्लीबाञ्चक्रिरे क्लीबाञ्चक्रिषे क्लीबाञ्चक्राथे क्लीबाञ्चक्रिड्वे क्लीबाञ्चक्रे क्लीबाञ्चक्रिवहे क्लीबाञ्चक्रिमहे। भुवि लिटि
क्लीबां बभूव क्लीबां बभूवतुः क्लीबां बभूवुः क्लीबां बभूविथ क्लीबां बभूवथुः क्लीबां बभूव क्लीबां बभूव क्लीबां बभूव बभूविव क्लीबां बभूविम असिडिटी क्लीबामास क्लीबामासतुः क्लीबामासुः क्लीबामासिथ क्लीबामासतुः क्लीबामास क्लीबामास क्लीबामासिव क्लीबामासिम लुटि क्लीबिता क्लीबितारौ क्लीबितारः क्लीबितासे क्लीबितासाथे क्लीबिताध्वे क्लीबिताहे क्लीबितास्वहे क्लीबितास्महे लृटि क्लीबिष्यते क्लीबिष्येते क्लीबिष्यन्ते क्लीबिष्यसे क्लीबिष्येथे क्लीबिष्यध्वे क्लीबिष्ये क्लीबिष्यावहे क्लीबिष्यामहे लोटि क्लीबतां क्लीबेतां क्लीबन्तां क्लीबस्व क्लीबेथां क्लीबध्वं क्लीबै क्लीबावहै क्लीबामहै लङि अक्लीबता अक्लीबेताम् अक्लीबन्ता अक्लीबथाः अक्लीबेथाम् अक्लीबध्वम् अक्लीबे अक्लीबावहि अक्लीबामहि विधिलिङि क्लीबेता क्लीबेयातां क्लीबेरन् क्लीबेथाः क्लीबेयाथां क्लीबेध्वं क्लीबेया क्लीबेवहि क्लीबेमहि एवं खलु आशीर्लिङि क्लीबिशीष्ट क्लीबिषीयास्तां क्लीबिषीरन् क्लीबिशीष्ठाः क्लीबिषीयास्थां क्लीबिषीढ्वं क्लीबिषीय क्लीबिषीवहि क्लीबिषीमहि लुङि अक्लीबिष्ट अक्लीबिषाताम् अक्लीबिषत अक्लीबिष्ठाः अक्लीबिषाथाम् अक्लीबिढ्वम् अक्लीबिषि अक्लीबिष्वहि अक्लीबिष्महि लृङि अक्लीबिष्यत अक्लीबिष्येताम् अक्लीबिष्यन्त अक्लीबिष्यथाः अक्लीबिष्येथाम् अक्लीबिष्यध्वम् अक्लीबिष्ये अक्लीबिष्यावहि अक्लीबिष्यामहि सम्यक् इति क्विपः पक्षे क्विबभावपक्षे तु नाम क्यङः पक्षे तु क्लीबाय तदेव अकृतार्धातुकयोर्दीर्घ इत्यादिकं सर्वं स्मर्तव्यम् अत्र लटि क्लीबायते क्लीबायेते क्लीबायन्ते क्लीबायसे क्लीबायेथे क्लीबायध्वे क्लीबाये क्लीबायावहे क्लीबायामहे ततः लिटि क्रीलिटि क्लीबायाञ्चक्रे क्लीबायाञ्चक्राते क्लीबायाञ्चक्रीडे क्लीबायाञ्चक्रिषे क्लीबायाञ्चक्राथे क्लीबायाञ्चक्रिड्वे क्लीबायाञ्चक्रे क्लीबायाञ्चक्रिवहे क्लीबायाञ्चक्रिमहे बहुलिटि क्लीबायां बभूव क्लीबायां बभूवतुः क्लीबायां बभूवुः क्लीबायां बभूविथ क्लीबायां बभूवथुः क्लीबायां बभूव क्लीबायां बभूव क्लीबायां बभूविव क्लीबायां बभूविम असिलिटि क्लीबायामास क्लीबायामासतुः क्लीबायामासुः क्लीबायामासिथ क्लीबायामासतुः क्लीबायामास क्लीबायामास क्लीबायामासिव क्लीबायामासिम लुटि क्लीबायिता क्लीबायितारौ क्लीबायितारः क्लीबायितासि क्लीबायितास्थः क्लीबायितास्थ क्लीबायितास्मि क्लीबायितास्वः क्लीबायितास्मः आत्मनेपदेव खलु क्लीबायितासे क्लीबायितासाथे क्लीबायिताध्वे क्लीबायिताहे क्लीबायितास्वहे क्लीबायितास्महे लृटि क्लीबायिष्यते क्लीबायिष्येते क्लीबायिष्यन्ते क्लीबायिष्यसे क्लीबायिष्येथे क्लीबायिष्यध्वे क्लीबायिष्ये क्लीबायिष्यावहे क्लीबायिष्यामहे लोटि क्लीबायतां क्लीबायेतां क्लीबायन्तां क्लीबायस्व क्लीबायेथां क्लीबायध्वं क्लीबायै क्लीबायावहै क्लीबायामहै लङि अक्लीबायत अक्लीबायेताम् अक्लीबायन्त अक्लीबायथाः अक्लीबायेथाम् अक्लीबायध्वम् अक्लीबाये अक्लीबायावहि अक्लीबायामहि विधिलिङि क्लीबायेत क्लीबायेयातां क्लीबायेरन् क्लीबायेथाः क्लीबायेयाथां क्लीबायेध्वम्
क्लीबायेया क्लीबायेवहि क्लीबायेमहि आशीर्लिङ्गि क्लीबायिषीष्ट क्लीबायिषीयास्तां क्लीबायिषीरन् क्लीबायिषीष्ठाः क्लीबायिषीयास्थां क्लीबायिषीढ्वम् क्लीबायिषीय क्लीबायिषीवहि क्लीबायिषीमहि लुङि अक्लीबायिष्ट अक्लीबायिषाताम् अक्लीबायिषत अक्लीबायिष्ठाः अक्लीबायिषाथाम् अक्लीबायिढ्वम् अक्लीबायिषि अक्लीबायिष्वहि अक्लीबायिष्महि लृङि अक्लीबायिष्यत अक्लीबायिष्येताम् अक्लीबायिष्यन्त अक्लीबायिष्यथाः अक्लीबायिष्येथाम् अक्लीबायिष्यध्वम् अक्लीबायिष्ये अक्लीबायिष्यावहि अक्लीबायिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे होडते इति नाम होड इति क्विबन्तस्य लटिरूपाणि उक्तानि सन्ति। अग्रे रूपाणि वदामः। तत्र लिटि होडाञ्चक्रे इति मूले रूपं दत्तमस्ति, वदामः। होडाञ्चक्रे होडाञ्चक्राते होडाञ्चक्रिरे होडाञ्चक्रिषे होडाञ्चक्राथे होडाञ्चक्रिढ्वे होडाञ्चक्रे होडाञ्चक्रिवहे होडाञ्चक्रिमहे। एवं खलु। ततः भुविलिटि होडां बभूव होडां बभूवतुः होडां बभूवुः होडां बभूविथ होडां बभूवथुः होडां बभूव होडां बभूव होडां बभूविव होडां बभूविम असिलिटि होडामास होडामासतुः होडामासुः होडामासिथ होडामासथुः होडामास होडामास होडामासिव होडामासिम। ततः लुटि होडिता होडितारौ होडितारः होडितासे होडितासाथे होडिताध्वे होडिताहे होडितास्वहे होडितास्महे लृटि होडिष्यते होडिष्येते होडिष्यन्ते होडिष्यसे होडिष्येथे होडिष्यध्वे होडिष्ये होडिष्यावहे होडिष्यामहे लोटि होडतां होडेतां होडन्तां होडस्व होडेथां होडध्वं होडयि होडावहयि होडामहै लङि अहोडता अहोडेताम् अहोडन्ता अहोडथाः अहोडेथाम् अहोडध्वम् अहोडे अहोडावहि अहोडामहि विधिलिङि होडेता होडेयातां होडेरन् होडेथाः होडेयाथां होडेध्वम् होडेय होडेवहि होडेमहि आशीर्लिङि होडिशीष्ट होडिशीयास्तां होडिशीरन् होडिशीष्ठाः होडिशीयास्थां होडिशीढ्वम् होडिशीय होडिशीवहि होडिशीमहि लुङि अहोडिष्ट अहोडिशाताम् अहोडिषत अहोडिष्ठाः अहोडिशाथाम् अहोडिढ्वम् अहोडिषि अहोडिष्वहि अहोडिष्महि लृङि अहोडिष्यत अहोडिष्येताम् अहोडिष्यन्त अहोडिष्यथाः अहोडिष्येथाम् अहोडिष्यध्वम् अहोडिष्ये अहोडिष्यावहि अहोडिष्यामहि। सम्यक्। ततः क्यङः पक्षे अकृसार्वधातुकयोर्दीर्घे सति तत्र होडाय इति नामधातुः भवति। अस्य लटि होडायते होडायेते होडायन्ते होडायसे होडायेथे होडायध्वे होडाये होडायावहे होडायामहे लिटि तत्रापि क्रीलिटि होडायाञ्चक्रे होडायाञ्चक्राते होडायाञ्चक्रिरे होडायाञ्चक्रिषे होडायाञ्चक्राथे होडायाञ्चक्रिढ्वे होडायाञ्चक्रे होडायाञ्चक्रिवहे होडायाञ्चक्रिमहे भुविलिटि होडायां बभूव होडायां बभूवतुः होडायां बभूवुः होडायां बभूविथ होडायां बभूवथुः होडायां बभूव होडायां बभूव होडायां बभूविव होडायां बभूविम असिलिटि होडायामास होडायामासतुः होडायामासुः होडायामासिथ होडायामासथुः होडायामास होडायामास होडायामासिव होडायामासिम लुटि
होडायिता होडायितारौ होडायितारः होडायितासे होडायितासाथे होडायिताद्वे होडायिताहे होडायितास्वहे होडायितास्महे लृटि होडायिष्यते होडायिष्येते होडायिष्यन्ते होडायिष्यसे होडायिष्येथे होडायिष्यध्वे होडायिष्ये होडायिष्यावहे होडायिष्यामहे लोटि होडायतां होडायेतां होडायन्तां होडायस्व होडायेथां होडायुध्वं होडायै होडायावहै होडायामहै लङि अहोडायता अहोडायेताम् अहोडायन्त अहोडायथाः अहोडायेथाम् अहोडायध्वम् अहोडाये अहोडायावहि अहोडायामहि विधिलिङि होडायेता होडायेयातां होडायेरन् होडायेथाः होडायेयाथां होडायेध्वम् होडायेय होडायेवहि होडायेमहि आशीलिङि होडायिशीष्ट होडायिषीयास्तां होडायिषीरन् होडायिशीष्ठाः होडायिषीयास्तां होडायिषीढ्वम् होडायिषीय होडायिषीवहि होडायिषीमहि ततः लुङि अहोडायिष्ट अहोडायिषाताम् अहोडायिषत अहोडायिष्ठाः अहोडायिषाथाम् अहोडायिढ्वम् अहोडायिषि अहोडायिष्वहि अहोडायिष्महि लृङि अहोडायिष्यत अहोडायिष्येताम् अहोडायिष्यन्त अहोडायिष्यथाः अहोडायिष्येथाम् अहोडायिष्यध्वम् अहोडायिष्ये अहोडायिष्यावहि अहोडायिष्यामहि इमानि रूपाणि भवन्ति। एवञ्च आचारे अवगल्भक्लीब होडेभ्यः क्विब्वा वक्तव्यः क्विब्वा इति वार्तिकगतः विशेषः अस्माभिः पठितः। इदानीम् अग्रे वार्तिकं पठामः। व्याख्याता इङ्गितं करोति सर्वप्रातिपदिकेभ्यः इति मूले पश्यामश्चेत् सर्वप्रातिपदिकेभ्यः क्विब्वा वक्तव्यः आचारक्विबेव अयम् अत एव कथयति आचारे इति शेषः आचारे अयं क्विब् वक्तव्यः इति उच्यते। समीचीनं। ततः इदानीम् अत्र पश्यामः वार्तिकस्य कः अर्थः। वार्तिकस्य अर्थः सरल एव। सर्वाण्यपि प्रातिपदिकानि यानि वर्तन्ते तेभ्यः क्विब् विकल्पेन वक्तव्यः इति भावः। पक्षे क्यङपि भवत्येव इति भावः। अग्रे कथयति व्याख्याता ननु अनेनैव वार्तिकेन सिद्धे आचारे वगल्भ इति वार्तिकं व्यर्थमित्यतः पूर्ववार्तिकं त्विति मूले उक्तं पूर्ववार्तिकं तु अनुबन्धासञ्जनार्थम् इति मानव अनुबन्ध आसञ्जनार्थम् इति किं कोऽर्थः नाम अन्त्यवर्णस्य इतसंज्ञा सिद्ध्यर्थमित्यर्थः। आसञ्जनं नाम सिद्धिः। एवं खलु इत्यपि परन्तु एतद्वार्तिकारम्भसामर्थ्यात् भूतपूर्वगत्याश्रयणेन अनेकाचः आं भवति इत्यपि तत्र प्रतिपादितं खलु तदपि न विस्मर्तव्यं। सम्यक् कथयति तर्हि तत्र नाम पूर्ववार्तिकं यद् वर्तते क्विब् ग्रहणं व्यर्थमित्यतः आह। तत्र क्विब् अनूद्यते इति मूले पश्यन्तु। तत्र क्विब् अनूद्यते कोऽर्थः कथयति तत्सन्नियोगेन अनुबन्धसङ्गार्थमित्यर्थः। नाम क्विपि सति नाम क्विपि परत एव तत्र अचः अनुबन्धत्वं भवतु इत्युच्यते इति भावः।
एवं खलु। नाम वस्तुतः तत्र क्विप् तु अनेनैव वार्तिकेन सिद्ध्यति, परन्तु क्विपि परतः अन्त्यवर्णस्य तत्र किमुक्तं तत्सन्नियोगेन अनुबन्धसङ्गार्थमिति भावः। नाम तत्सन्नियोगेन तत्र अनुबन्धत्वं भवति इति कथनाय वा इति। यद्यपि मूले तु तथा नोक्तं, मूले तु तत्र क्विप् अनूद्यते तावदेव। नाम अनेनैव सिद्धः पुनः तत्र उच्यते इति तावदेव, अनूच्यते इति तावदेव। एवं खलु। अग्रे कथयति पदकार्यन्नेति किमुच्यते, प्रातिपदिकग्रहणात् इह सुपः इति न सम्बध्यते। ओहो, तथा वा? सर्वप्रातिपदिकेभ्यः इति सुपात्मनः क्यचित् उक्तः सुपः इति न सम्बध्यते। एवं खलु। अतः तदेव पदकार्यन्न इति राजनतीत्यादौ नलोपादिकं नेत्यर्थः इति भावः। नलोपः प्रातिपदिकान्तसिद्धेन अन्यथा नलोपः खलु स्यात्। अतः राजानति न तु राजनति इति इत्यस्ति। कस्य अन्यथा अन्तर्वर्तिविभक्त्या पदत्वान् नलोपादिकं स्यात् इति भावः। अतः प्रातिपदिकादेव अयं क्विप्, न तु सुबन्तात् अथवा पदात् वा। एवं खलु। कृष्ण इव आचरति कृष्णति अतो गुणे इति शपासः पररूपं। कथयति कृष्णशब्दात् क्विबन्तात् लडादौ शपि अतो गुणे इति पररूपमित्यर्थः। एवं खलु। तर्हि लटिरूपाणि वदामः। कृष्णति कृष्णतः कृष्णन्ति कृष्णसि कृष्णत्थः कृष्णथ कृष्णामि कृष्णावः कृष्णामः। एवं खलु। ततः लिटः एकं रूपं कथयति व्याख्याता। कृष्णाञ्चकार कृष्णाञ्चकार कृष्णाञ्चक्रतुः कृष्णाञ्चक्रुः कृष्णाञ्चकरथ कृष्णाञ्चक्रतुः कृष्णाञ्चक्र कृष्णाञ्चकार कृष्णाञ्चकर कृष्णाञ्चकृव कृष्णाञ्चकृम। लुटि कथय नैव लुटि कथयिष्यति, परन्तु ततः पूर्वं वयं भुविलिटि असिलिटि चापि रूपाणि कथयामः। तत्र भुविलिटि कृष्णां बभूव कृष्णां बभूवतुः कृष्णां बभूवुः कृष्णां बभूविथ कृष्णां बभूवथुः कृष्णां बभूव कृष्णां बभूव कृष्णां बभूविव कृष्णां बभूविम। असिलिटि कृष्णामास कृष्णामासतुः कृष्णामासुः कृष्णामासिथ कृष्णामासथुः कृष्णामास कृष्णामास कृष्णामासिव कृष्णामासिम। तदनन्तरं लुटि कथयति। कृष्णिता कृष्णितारो कृष्णितारः कृष्णितासि कृष्णितास्थः कृष्णितास्थ कृष्णितास्मि कृष्णितास्वः कृष्णितास्मः। लिटि कथयति। लृटि कथयति व्याख्याता। कृष्णिष्यति कृष्णिष्यति कृष्णिष्यतः कृष्णिष्यन्ति कृष्णिष्यामि कृष्णिष्यावः कृष्णिष्यामः। मध्यमपुरुषे कृष्णिष्यसि कृष्णिष्यत्थः कृष्णिष्यथ कृष्णिष्यामि कृष्णिष्यावः कृष्णिष्यामः। ततः तत्र लोटि अपि च निमित्ताभावः तत्र आत्मनेपदं नास्ति इत्यपि स्मर्तव्यं, परस्मैपदमेव। एवं खलु। अग्रे लोटि कृष्णतु इति एकं रूपं दत्तवान् अस्ति व्याख्याता। अन्यानि रूपाणि वदामः। कृष्णतु कृष्णतात् कृष्णतां कृष्णन्तु कृष्णकृष्णतात् कृष्णतं कृष्णत कृष्णानि कृष्णाव कृष्णाम। लङः अग्रे कथयति अकृष्णत् अकृष्णत् अकृष्णताम् अकृष्णन् अकृष्णः अकृष्णतम् अकृष्णत अकृष्णम् अकृष्णाव कृष्णाम। विधिलिङ्गे कथयति कृष्णेत्। अन्यानि वदामः। कृष्णेत् कृष्णेतां कृष्णेयुः कृष्णेः कृष्णेतं कृष्णेत कृष्णेयं कृष्णेव कृष्णेम। आशीर्लिङ्गे कथयति कृष्णायात् कथयति अतो लोपात् परत्वात् अकृतसार्वधातुकयोर्दीर्घः इति दीर्घः भवति इति भावः। पूर्वप्रतिषेधः
पूर्वविप्रतिषेधस्य विहितत्वात् अतो लोप इत्यन्ये मतभेदः वर्तते। अस्तु, मूले यद्यपि एषा चर्चा नास्ति, अतः वयम् एकविधमेव रूपम् अत्र कथयामः। कृष्णायात् कृष्णायास्तां कृष्णायासुः, कृष्णायाः कृष्णायास्तं कृष्णायास्त, कृष्णायासं कृष्णायास्व कृष्णायास्म। सम्यक् अग्रे लुङ् भवति, तस्यापि रूपाणि कथयामः, व्याख्यात्रा तु नोक्तानि। अकृष्णीत् अकृष्णीता, अकृष्णिष्टाम् अकृष्णिषुः, अकृष्णीः अकृष्णिष्टम् अकृष्णिष्टा, अकृष्णिषम् अकृष्णिष्व अकृष्णिष्म। सम्यक्। ततः लुङि अकृष्णिष्यत् अकृष्णिष्यताम् अकृष्णिष्यन्, अकृष्णिष्यः अकृष्णिष्यतम् अकृष्णिष्यता, अकृष्णिष्यम् अकृष्णिष्याव अकृष्णिष्याम। समीचीनम्। इमानि रूपाणि अत्र भवन्ति। एवं खलु। वा इत्युक्तं खलु, अतः पक्षे क्यङ् अपि भवति, परन्तु क्यङ् सन्दर्भे मूलचर्चा नास्ति, अतः वयमपि रूपाणि न वदन्तः स्मः। कृष्ण इव आचरति, कृष्णायते इत्यादीनि रूपाणि अस्माभिः पूर्वं साधितान्येव सन्ति। अस्तु, लृङ्लकारेण उक्तानि क्रमेण लृङ्लकारे अपि वक्तव्यानि। अकृष्णिष्यत् अकृष्णिष्यताम् अकृष्णिष्यन्, अकृष्णिष्यः अकृष्णिष्यतम् अकृष्णिष्यता, अकृष्णिष्यम् अकृष्णिष्याव अकृष्णिष्याम। सम्यक्। ततः अग्रे विशेषः तु न उच्यते। अ इवेति, मूले पश्यन्तु, अ इवाचरति अति अतः अन्ति। कथयति अह विष्णुः सः इव इत्यर्थः इति। तत्र च कथयति अति, मूले अति अतः अन्ति इति प्रथमपुरुषस्य रूपाणि दत्तानि सन्ति खलु। तत्र कथयति शपारूपम्, एवं खलु। अति अतः अन्ति इति प्रथमपुरुषे, असि अथः अथ इति मध्यमपुरुषे, आमि आवः आमः इति उत्तमपुरुषे च व्याख्याता रूपाणि कथयन् अस्ति। समीचीनम्। अग्रे कथयति किम्, क्विप् प्रत्ययान्तत्वात् लिटि, कास् प्रत्ययादामन्तरे लिटि इति आम् प्रत्यमाशङ्क्याः प्रत्ययग्रहणमपनीय प्रत्ययग्रहणमपनीय अनेकाच् इत्युक्तेर्नाम् इत्युक्तेः न आम् इति तत्र उक्तं खलु, सर्वं पठितमस्ति अस्माभिः पूर्वं। नाम कास्यनेकाचां वक्तव्यः लिट् इति भावः। अयं तु अनेकाच् न, अयं तु एकाचेव, एवं खलु। अतः आम् न भवति। औ अतुः उः इति सिद्धरूपप्रदर्शनम् इति, एवं खलु। नाम कथं रूपाणि जायन्ते, तत्र प्रक्रियां दर्शयति व्याख्यातः, तत्र प्रक्रियां दर्शयति। द्वित्वं नाम तिप् अणल्, एवं खलु। अ अ णल् कथयति, णलि द्विर्वचनेचि इति लोपस्य निषेधः इति भावः इति द्वित्वं भवति। अ अ णल्, एवं खलु। ततः अतो गुणे अ णल्, अत आदेः इति दीर्घः, आ णल्, णल् औ वृद्धि, नाम तत्र आत औणलः इति अस्ति खलु, णलः औ अर्थात् आत औणलः, अतः आ औ वृद्धिः औ इत्येव लभ्यते। अस्तु, व्याख्याता एतत् कथयति द्वित्वे कृते अ अ अ नाम तृतीयः अ णलः अ इति स्थिते अन्तरङ्गत्वात् अतो लोपं बाधित्वा पररूपमिति भावः, अत आदेरिति, एवं खलु। एतेन दीर्घो भवति। कथयति न च
परत्वान्नित्यत्वात् अपवादत्वाच्च अतो गुणे इत्यस्मात् प्राग् अत आदेः इत्यस्य प्रवृत्तिरितिवाच्यं तस्य बहिरङ्गत्वात् अत आदेः इत्यस्य अपवादत्वेपि आनर्द इत्यत्र हरादिशेषात् प्रागेव परत्वात् अत आदेः इत्यत्र चरितार्थत्वेन बाधकत्वासम्भवात् अपवादोऽपि यद्यन्यत्र चरितार्थस्तर्ह्यन्तरङ्गेण बाध्यते इत्युक्तेरित्यन्यत्र विस्तरः। किमपि नास्ति, प्रक्रियागतः एव विशेषः सिद्धान्तश्च। अपवादोऽपि यद्यन्यत्र चरितार्थस्तर्हि अन्तरङ्गेण बाध्यते इति काचित् परिभाषा तस्याः वस्तुतः अस्याः परिभाषायाः अवगमनाय अतीव उपयुक्तं स्थलमिदं वर्तते। एवं खलु, अपवादोऽप्यन्तरङ्गेण बाध्यते। अपवादोऽपि यद्यन्यत्र चरितार्थस्तर्हि अन्तरङ्गेण तस्य बाधो भवति इति भावः। अतः अन्तरङ्गत्वात् अतोलोपं बाधित्वा पररूपम् अत्र भवति इति भावः। सम्यक् अग्रे अग्रे गते यद्यप्यत्र प्रक्रियाव्युत्क्रमे फलविशेषो नास्ति तथापि न्याय्यत्वादेवम् उक्तम् इति भावः। नाम कथञ्चित् वा नाम अतोलोपो वा अथवा अतादेः वा इति दोषः नास्ति, परन्तु न्याय्यत्वात् क्रमस्तु अयमेव खलु इति भावः। अणल औ इति पररूपे दीर्घे च आ इति स्थिते आत औणलः इति औत्वम् इति भावः। वृद्धिरिति आ औ इति स्थिते वृद्धिरेचिति वृद्धिरित्यर्थः। तथा च औ इति रूपं परिनिष्ठितं नाम प्रथमपुरुषस्य एकवचने लिटि इदं रूपं भवति इति भावः। एवं खलु। अग्रे कथयति अतुसादिष्विति। अतुसादिषु तु अतुसः पूर्वं रूपम् एकं दत्तं खलु मूले एव अतुः इति, बहुवचने च उः इति कथयति। अतुसादिषु तु आतोलोप इति च इति आल्लोपः। एवं खलु कथयति अ अतुस् अ उस् नाम अ अतुस् इति द्विवचने अ उस् इति बहुवचने च स्थितिः दर्शिता अस्ति इति स्थिते। द्वित्वे पररूपे अत आदेः इति दीर्घे आतोलोप इति इत्यर्थः। अतुः उः इति प्रत्ययमात्रं शिष्यते इति भावः। अग्रे थलि इति द्वित्वे दीर्घे आल्लोपे इथ अथुः आ सम्यक् इति मध्यमपुरुषे उत्तमपुरुषे औ इव इमः औ इव इम इति च रूपाणि भवन्ति। इमानि मूले न दत्तानि सन्ति, व्याख्यात्र स्पष्टीकरणं क्रियमाणमस्ति। कथयति वस्तुतस्तु कास्यनेकाजग्रहणमिति वार्तिकव्याख्यावसरे प्रत्ययग्रहणमपनीयेति भाष्ये नोक्तम्। ओहो तथा अस्ति वा। कासेश्च प्रत्ययान्तात् आमिति लभ्यते। अतः एव आचारवगल्भक्लीबवहोडेभ्यः इति वार्तिके अवगल्भहाञ्चक्रे इत्यादौ अन्त्यवर्णस्य अनुबन्धत्वेन एकाच्त्वेपि कासप्रत्ययादामन्त्रे लिटि इति आम् इत्युक्तं भाष्ये इति शब्देन्दुशेखरे प्रपञ्चितम्। ओहो शब्देन्दुशेखरे दीक्षितः खण्डितः अस्ति। एवं खलु नाम इति अपनीय आं वक्तव्यः इति भाष्यस्य प्रकारान्तरेण निर्वाहं कृतवान् अस्ति दीक्षितः। वस्तुतः तथा नास्ति। तत्र कास् प्रत्ययामन्त्रे लिटि इत्यत्रैव व्याख्याभेदेन रूपाणि साध्यन्ते। अस्तु मूले अत्र अयं विचारः नास्ति, व्याख्यात्र अतिरिक्ततया अयं विचारः अत्र उच्यमानः वर्तते। समीचीनम्। इति लिटि रूपाणि भवन्ति। अधुना लुटि अग्रे यानि ये लकाराः विशिष्टाः सन्ति तेषु अपि रूपाणि वक्तव्यानि खलु। तत्र मूलतः धातुः भवति क्विबन्तः अ इति तासि इति तत्र आतोलोपः इत्यनेन आकारस्य लोपः भवति। अतः तत्र इता नाम तत्र इता इतारौ इतारः इतासि इतास्थः इतास्थ इतास्मि इतास्वः इतास्मः इमानि रूपाणि भवन्ति। लृटि तो तत्र अतोलोपः इत्यादिकं कृत्वा पूर्वमपि अतोलोपः अधुनापि अतोलोपः इत्यादिकं कृत्वा इष्यति इष्यतः इष्यन्ति इष्यसि इष्यत्थः इष्यतः इष्यामि इष्यावः इष्यामः। तत्र इकारः इड्रूप एव श्रूयमाणः अस्ति इति भावः। ततः इष्यति इष्यतः इष्यन्ति इष्यसि इष्यतः इष्यतः इष्यामि इष्यावः इष्यामः। लोटि अतु अतात् अताम् अन्तु अ अतात् अतम् अत
अ अतात् अतम् अत आनि आव आम। सम्यक्। ततः लङि आत आताम् आन् आह आतम् आत आम् आव आम इमानि रूपाणि भविष्यन्ति। विधिलिङि तत्र एत एताम् एयुः एः एतम् एत एयम् एव एम सर्वं नाम यासोट् तत्र इ आदेशादिकं यदि कुर्मः तदा एतत् सर्वं लभ्यते। विधिलिङि उक्तानि। अधुना आशीलिङि वदामः। यात् यास्तां यासुः याः यास्तं यास्त यासं यास्व यास्म। समीचीनम्। तद् अतोलोपः इति कारणात् सर्वत्र एवं जायमानं भवति। नाम विशिष्टानि रूपाणि विचित्राणि च इव दृश्यमानानि सन्ति। लुङि तु तत्र एवम् आम् अजादिः खलु धातुः। अतः आडजादीनाम् इति भविष्यति खलु। अतः ऐत ऐष्टाम् ऐषुः ऐः ऐष्टम् ऐष्ट ऐषम् ऐष्व ऐष्म एवं खलु इति अत्र रूपाणि। ततः लृङि ऐष्यत् ऐष्यताम् ऐष्यन् ऐष्यः ऐष्यतम् ऐष्यत ऐष्यम् ऐष्याव ऐष्याम एवम् अत्र रूपाणि भवन्ति। नाम विशेषः एषः। यद्यपि व्यवहारः तथा अधिकः नास्ति परन्तु एकवर्णपर्यायस्यापि शब्दस्य कश्चन अर्थः वाङ्मये भवति खलु। अतः तत् पुरस्कृत्य अ इव आचरति अतः अति अतः अन्ति इत्यादीनि रूपाणि सम्भवन्त्येव। एवं खलु। अह अर्थात् विष्णुः विष्णोः अर्थे प्रयुज्यते। इदानीमग्रे स्त्रीलिङ्गात् शब्दात् क्विपि उदाहरन् अस्ति। तत्रापि टाबन्तात् मालेवाचरति मालाथि। ओहो व्याख्यात्र अन्यानि रूपाणि दत्तानि सन्ति खलु। पश्यन्तु मया तानि अस्तु न पठितानि। पठामः व्याख्यामपि पठामः। शब्देन्दुशेखरे प्रपञ्चितम् इत्यतः अग्रे पठामः। इता इष्यति अतु अताम् अताम् अन्तु अ अतात् अतम् अत आनि आव आम इति लोटि। आत आतम् आन् आह आतम् आत आम आव आम इति लङि। विधिलिङि एत एताम् एयुः एः एताम् एत एयम् एव एम इति लुटि। नैव एत एताम् एतौ इति विधिलिङि। विधिलिङि तदनन्तरं लङि आशीलिङि यात यास्तां यासुः लुङि कथयति इट् ईट् इट् ईट् इति सिजलोपे आटश्चिति वृद्धिं बाधित्वा परत्वात् अतोलोपे ईटा सह आटो वृद्धौ ऐत ऐष्टाम् ऐषुः स्या ऐषुः इत्यादि इति केचित्। पक्षान्तरमपि अस्ति अत्र। पश्यन्तु आर्धधातुकोपदेशकाले एव परत्वात् अतोलोपे अङ्गस्याभावात् आट न इत्यन्ये। अतः ईत इष्टाम् ईषुः तेषां मते कथं रूपाणि। ईत ईष्टाम् ईषुः ईः ईष्टम् ईष्ट ईशम् ईश्व ईष्म इति लुङि। मतभेदः अस्ति भोः। मूले यद्यपि इदं सर्वं नास्ति परन्तु अस्माभिः द्रष्टव्यं। लृङः ऐष्यत् इति दत्तं। तानि तु अस्माभिः उक्तान्येव सन्ति। सम्यक्। एवञ्च व्याख्यात्र अस्मत्सौकर्यार्थम् इमानि सर्वाणि अपि रूपाणि अत्र सुप्रदत्तानि। अस्तु अग्रे तदेव मया यः विचारः आरब्धः आसीत् यत् टावन्तशब्दः स्त्रीलिङ्गे माला तस्मात् क्विबन्तरूपम् अग्रे अथवा क्विबन्तस्य विशेषमग्रे कथयन् अस्ति ग्रन्थकारः इति। व्याख्याता कथयति ननु मालाशब्दस्य टाप् प्रत्ययान्तत्वेन प्रातिपदिकत्वाभावात् ततः कथं क्विब इत्यतः आह लिङ्गविशिष्टेति मूले पश्यन्तु। मालेवाचरति मालाति लिङ्गविशिष्टपरिभाषया एकादेशस्य पूर्वान्तत्वाद्वा क्विपु इति। सम्यक् कथयति व्याख्याता। वस्तुतस्तु आवन्तेभ्यः आचारे क्विब् नास्त्येव इति विश्वपाशब्दनिरूपणे प्रपञ्चितम्। तत्रैव द्रष्टव्यम्। तथापि अत्र उच्यमानं वर्तते। अस्तु पूर्वान्तवद्वा
पूर्वान्तत्वाद् वा क्विप् इत्युक्तं खलु। पूर्वान्तपदभावो नाम तद् एतद् किम् इत्युच्यते, आद्यन्तवदेकस्मिन्नैव अन्तादिवच्च योऽयमेकादेशः स पूर्वस्यान्तवत् स्यात् परस्यादिपदः स्यात्। तथा चेत् पूर्वस्यान्तपदभावे प्रातिपदिकत्वमेव लभ्यते, अतः क्विप् भवति इति भावः। अस्तु, तर्हि मालाति मालातः मालान्ति, मालासि मालाथः मालाथः, मालामि मालावः मालामः, एवं रूपाणि लटि स्युः खलु। लिट आरभ्य रूपाणि अपि च व्याख्यागतांश्च अग्रिमान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठस्तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं दोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्य अस्य अस्माकं क्रमे एषः अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।